वायुक्रियाधिकरणम्। शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। नमः सर्वेभ्यः। स्वामिभ्यः अपि मदीयप्रणामान् वितीर्य यथाशक्ति यथामति च ब्रह्मसूत्रेषु वायुक्रियाधिकरणम् अधिकृत्य यथामति प्रस्तौमि। समयनिर्देशः क्रियताम् इति, अन्यथा सप्तभ्यः अथवा सप्तानां समयस्य उल्लङ्घनम् अतिक्रमः अभावः इत्यादिकं भवेत्। अतः समयनिर्देशः कृपया क्रियताम् इति प्रार्थये। चत्वारिंशत् निमेषाः मम ततः भवद्दत्त घण्टाद्वयकाले द्विवादनपर्यन्तं वा? द्विवादन द्विवादनपर्यन्तं। द्वितीयाध्यायस्य चतुर्थपादस्य पञ्चमम् अधिकरणं वायुक्रियाधिकरणम् इति। इदञ्च अधिकरणं चतुस्सूत्रात्मकम्। तत्र आदौ इतः प्राक् प्राणविषये विचारः आरब्धः चतुर्थपादे। तत्र प्राणः नाम कः? नाम तत्र प्राणशब्दः प्राणस्य प्राणः इत्यनेन परब्रह्मण्यपि श्रूयते, क्वचित् हिरण्यगर्भे श्रूयते, क्वचित् अमुख्यप्राणरूपेण इन्द्रियाणामपि प्राणत्वं तत्र श्रूयते। तेषां संख्यादिविषयञ्च तत्र पूर्वं अधिकरणे च तत् विचारितं। तदुत्तरं मुख्यप्राणस्य विषये विचारः। तत्र मुख्यप्राणस्य स्वरूपजिज्ञासा अत्र भवति। पूर्वस्मिन् अधिकरणे प्राणश्रैष्ठ्याधिकरणे श्रेष्ठश्च इत्यनेन प्राणस्य श्रैष्ठ्यं तत्र निरूपितम्। इदानीं किं स्वरूपः पुनः प्राणः इति प्रकृते अस्मिन् अधिकरणे विचार्यते। अतः यः प्राणः स वायुः स एष वायुः पञ्चविधः प्राणापानो व्यान उदानः समानः इत्यनेन प्राणः वायुः इति श्रूयते। अतः अत्र वायुविशेषः एव प्राणः वा अथवा तत्र सांख्यकारिकासु सांख्यदर्शने च सामान्या करणवृत्तिः प्राणाद्या वायवः पञ्च इति भाष्ये तु अयं पाठः सामान्या करणवृत्तिरिति, किन्तु सांख्यकारिकासु तु सामान्यकरणवृत्तिः इति श्रूयते। अर्थभेदस्तु नास्ति। तर्हि तत्र तु करणानां या वृत्तिः अस्ति सा प्राणः इति तत्र श्रूयते। अतः अत्र संशयः भवति, किं स्वरूपः प्राणः, किं वायुरूपः उत करणवृत्तिरूपः वा इति संशयः। संशये सति तत्र प्रथमं सूत्रं भवति न वायुक्रिये पृथगुपदेशात् इति। इन्द्रियाणि एकादशेन्द्रियाणि अत्र करणरूपेण अभिप्रेतानि, तेषां वृत्तिर्वा इति। तर्हि तत्र प्रथमं सूत्रं न वायुक्रिये पृथगुपदेशात् इति। नाम प्राणः न वायुरूपः नापि क्रियारूपः, नाम करणवृत्तिरूपः। किमर्थं पृथगुपदेशात् इति तदेव उच्यते। तत्र
प्राण एव ब्रह्मणश्चतुर्थः पादः स वायुना ज्योतिषा भाति च तपति च इति श्रूयते। प्राण एव ब्रह्मणश्चतुर्थः पादः सः वायुना भाति च तपति च इति प्राणात् वायुः पृथक् उपदिष्टो विद्यते। अभेदे सति पृथक् उपदेशः न संभवति। अतः तस्यैव कश्चिद् वायुविशेषः ज्योतिरूपः तृतीयान्ततया तत्र उपदिष्टः अस्ति। तस्य सः प्राणः वायुना ज्योतिषा भाति च तपति च इति तत्र निर्दिष्टं विद्यते। भानम् एवं तपनम् उभयमपि उभयथा क्रियते इति वा? न, तत्र अभिप्रायः किमत्र अभिप्रेतं पृथगुपदेशः इति अभिप्रायः। प्राणापेक्षया वायुः पृथगुपदिष्टः। पृथगुपदिष्टश्चेत् तयोः भेदः अस्ति इति ज्ञायते। अतः प्राणः वायुः न भवेत् इति प्रकृते भवति। एवमेव प्राणसंवादेषु, प्राणसंवादः नाम यत्र इन्द्रियादि संवादः भवति तत्र इन्द्रियेभ्यः पृथक्तया प्राणः श्रूयते। एवमेव अन्यत्र एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुः इत्यपि श्रूयते। एतस्मात् जायते प्राणः इति प्राणशब्दात् एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च खं वायुः इति अस्ति। तर्हि अत्र प्राणापेक्षया इन्द्रियाणाम् एवं वायोश्च पृथक् उपदेशो विद्यते। अनेनापि इन्द्रियेभ्यः प्राणः भिन्नः इति ज्ञायते। करणस्य करणवृत्तेश्च अभेदात्, यतः तत्र किं विपरिणामः एव इति कृत्वा अभेदात् यतः इन्द्रियेभ्यः प्राणः भिन्नः ततः एव इन्द्रियवृत्तिभ्यः अपि प्राणः भिन्नः इति सिद्ध्यति। अतः न वायुक्रिये पृथगुपदेशात् इति। तर्हि तत्र आशंका पञ्जरचालनन्यायेन प्राणः इति वृत्तिविशेषः एव सम्भवति इति। किमत्र कः अभिप्रेतः विषयः इत्युक्तौ एकस्मिन् पञ्जरे 11 पक्षिणः पृथक् व्यापार विशिष्टाः सन्तः अपि सम्भूय पञ्जरं चालयन्ति। तथा च 11 पक्षिणां पृथक् यद्यपि स्वतन्त्रव्यापारः विद्यते तथापि सम्भूय तु एकेन व्यापारेण पञ्जरस्य चालनम् इति कर्म क्रिया तत्र दृश्यते। तद्वदेव शरीरात्मके पञ्जरे 11 इन्द्रियाणि स्वस्व किं व्यापारविशिष्टानि सन्त्यपि सम्भूय इदं शरीरमिति शरीराख्यं पञ्जरं चालयन्ति। तत्र यत् चालनम् अस्ति, शरीराख्यं चालनं, शरीरस्य चालनं, तस्याः वृत्तेः प्राणः इति संज्ञा। प्राणाख्यया वृत्त्या सम्भूय इन्द्रियाणि शरीरं चालयन्ति इति सम्भवति खलु। पक्षे वृत्तिः नाम का? वृत्तिर्नाम व्यापारः इति स्वीकर्तुं शक्यते। नाम किं चक्षुरिन्द्रियस्य वृत्तिः किम् इत्युक्तौ दर्शनं। प्राणस्य वृत्तिः तदेव उच्यते। न प्राणस्य वृत्तिः इति न, प्राणाख्या वृत्तिः नाम 11 इन्द्रियाणां यथा चक्षुरिन्द्रियस्य दर्शनमिति वृत्तिः, श्रोत्रेन्द्रियस्य श्रवणमिति वृत्तिः यथा, तद् किं प्रत्येकवृत्तयः सम्भूय तु एतेषां प्राणाख्या काचित् वृत्तिर्भवति। तदेव प्राणिति। नाम अयं शरीरे जीवः प्राणविशिष्टः इत्यस्य अभिप्रायः कः इत्युक्तौ एतेषाम् 11 अपि सम्भूय यत् कर्म भवति, क्रिया भवति अथवा वृत्तिर्भवति तस्यैव प्राणः। अत एव प्राणिति इति तत्र शब्दप्रयोगः क्रियते इति सम्भवति खलु। अतः करणवृत्तिरेव प्राणः, न तु तदपेक्षया भिन्नः। सम्भूय प्राणत्वं वर्तते चेत् प्राणै बहुवचनं प्राणः इत्येव तदेव प्राणशब्दः नाम यदा तु बहुवचने प्रयोगः तदा इन्द्रियवाचकः सः, इन्द्रियपरः प्राणशब्दः। एकवचने यदा प्रयोगः तेषां सम्मिष्टिकर्मप्रयोगः इति तत्र पूर्वक्षिणाम् अभिप्रायः भवति। न साधारणतया तु ज्ञायते एव यदि बहुवचने प्राणशब्दः प्रयुज्यते चेत् इन्द्रियमेव अर्थः इति तु प्रसिद्धमेव। इदानीम् एकवचने यत्र प्राणशब्दस्य प्रयोगः तस्मिन् विषये एव अयं विचारः।
पूर्वपक्षिणामभिप्रायस्तु कः इत्युक्तौ प्राणशब्देन तु सर्वेषाम् इन्द्रियाणां या वृत्तिर्भवति स एव प्राणः इति अभिप्रायः इति आशङ्का। न न उपनिषत्सु प्राणशब्दः यदा बहुवचने प्रयुज्यते तदा तु इन्द्रियाण्यत्येव अर्थः। पञ्चप्राण नाम पञ्चविधः इत्यस्ति। तत्र प्राणशब्दस्य बहुवचनं पञ्चवायूनां विषये नाम अवान्तरयः भेदः अस्माभिः उच्यते प्राणापानव्यानोदानोदानस्समानः इति। तत्र बहुवचनप्रयोगः न दृश्यते। बहुवचनप्रयोगः यत्र क्वापि दृश्यते तत्र इन्द्रियाण्यत्येव अर्थः, इन्द्रियपरः इत्येव प्रसिद्धं तत्र इति। अत्र करणवृत्तिरेव प्राणः, सर्वकरणवृत्तिरेव प्राणः भवतु इत्याशङ्कायाम् उच्यते। भवति लोके यतः दृश्यते इत्यतः पञ्जरस्थाः पक्षिणः प्रत्येकमपि स्वतन्त्र किं व्यापारविशिष्टाः सन्तः अपि सम्भूय पञ्जरं चालयन्ति इति तु तत् युज्यते यतः दृश्यते इत्यतः। परं पूर्वोक्त पञ्जरं यदि सर्वपक्षिणः सर्वेपि पक्षिणः सम्भूय उपरि किम् उत्क्रमणं यदि ऊर्ध्वगमनं क्रियते चेत् यदि पञ्जरं तथा पञ्जरस्य तथा गुरुत्वं न भवति चेत् अधिकं तद् अग्रे उपरि गच्छति इति मन्ये। तत्र शुकाः पञ्जरे निक्षिप्य एवं कुर्वन्ति। एकैकस्य शुकस्य एकैको व्यापारः भवति, तेन पञ्जरस्य चालनं न भवति। सर्वे शुकाः यदा व्यापारं कुर्वन्ति तदा पञ्जरस्य चालनं भवति। तद्वत् एकैकस्य इन्द्रियस्य व्यापारः सर्वेषाम् इन्द्रियाणां व्यापारसङ्घातः यः वर्तते सः प्राणशब्देन व्यवह्रियमाणः सन् शरीरं चालयन्ति इति अभिप्रायः। किन्तु इदं न घटते इति, यतः एकं तु अस्ति इदं दृश्यते यत् पञ्जरस्य चालनम् अस्ति तत् प्रत्यक्षतः सिद्धम् इति कृत्वा तत्र भवतु, तथा तु शरीरस्य चालनम् इति तु वक्तुं न शक्यते। यतः कुतः इत्युक्तौ शरीरे यानि एकादशेन्द्रियाण्युक्तानि तेषां यः व्यापारः अत्यन्तं विलक्षणः, नाम सजातीयः व्यापारः इति एकत्रापि वक्तुं न शक्यते। पञ्जरचालनदृष्टान्ते यदि पश्यामः सर्वेषां पक्षिणां सदृशव्यापारः भवति चेदेव पञ्जरस्य चालनं भवति। अत्र तु तथा साजात्यम् इन्द्रियाणां व्यापारे उपपादयितुं क्लिष्टम्। अतः प्रकृते प्राणाख्या वृत्तिः सर्वेषाम् इन्द्रियाणाम् इति न भवति। एवमेव किमादृत्य एतेषाम् एकादशत्वम् अङ्गीकृतम् इति चेत् विजातीयकार्यं स्वीकृत्यैव दर्शनं श्रवणम् एवं रूपेण वचनादान विहरण आनन्दरूपम् इत्येवं रूपेण विलक्षणकार्याधारेणैव सप्तगत्यधिकरणे इतः पूर्वं किमर्थं नाम कति अमुख्याः प्राणाः इति प्रश्ने सति तत्र संख्यायां प्रश्नः, अमुख्यप्राणानां संख्याविषयकः प्रश्नः पूर्वं कृतः। तत्र इयत्ता संख्या यतः सप्तत्वसंख्यां किम् आरभ्य 14 संख्यापर्यन्तम् अमुख्यप्राणानां संख्याः श्रूयन्ते। अतः नाम सप्तप्रभृति 14 संख्यासु कति नाम कियत् संख्याकाः प्राणाः भवन्ति इति निश्चये सति तत्र तु 11 इति निश्चितं। किमर्थम् 11 इत्युक्तौ कार्यवशात्, यतः तत्र रूपरसगन्धस्पर्शशब्दानां ज्ञानम्, एवमेव वचन आदान विहरण उत्सर्ग आनन्दाः इति 5 कर्मेन्द्रियाणां नाम प्रयोजनम्, एवं सर्वकालविषयः इति मनसः तत्र एकं ज्ञानम् इत्येवं रूपेण कार्यवैलक्षण्यवशात् एकादशत्वं तत्र निर्णीतं। तत्र कार्यस्य तु अत्यन्तं वैलक्षण्यमस्ति इत्यतः तत्र करणस्यापि तत्र वैलक्षण्यम् अत एव सिद्ध्यति इत्यतः करणव्यापारः तावत् अत्यन्तं विजातीयः एव। अतः साजात्यमपि तत्र उपपादयितुं न शक्यते इत्यतः अत्र प्राणकरणवृत्तिः इति तु न सम्भवति। तर्हि
कथम् इदानीं निर्णयः कथं तर्हि यः प्राणः स वायुः इति खलु उच्यते तर्हि वायुः इत्येव खलु ज्ञायते अस्माभिः वाक्यात् इति चेत् त उच्यते अध्यात्मम् आपन्नपञ्चव्यूहः प्राणो नाम भण्यते न तत्त्वान्तरं नापि वायुमात्रम् इति तत्र समाधानम् अध्यात्मम् आपन्नपञ्चव्यूहः नाम अध्यात्मं नाम शरीरस्य अन्तः आपन्नपञ्चव्यूहः पंच विविध नाम पंचधा विद्यमानः प्राणः इति भण्यते न तत्त्वान्तरं नापि वायुमात्रं न वायुः एव इति नापि तदपेक्षया अत्यन्तं भिन्नम् अतः यः प्राणः स वायुः इति भिद्यते वायुः एव तर्हि किं वायुरेव चेत् पुनः प्राणः इति किमर्थं संज्ञायते चेत् न वायुमात्रं कीदृशः वायुः इति चेत् शरीरस्य अन्तः विद्यमानः वायुः तर्हि बहिः विद्यमानः वायुमात्रमित्यनेन बहिः इति तथा च शरीरात् बहिः विद्यमानः वायुः इति उच्यते शरीरस्य अन्तः विद्यमानः प्राणः इति उच्यते नास्ति नास्ति अस्य पुनः कार्यान्तरं विद्यते तदपि उच्यते अग्रे बहिर्विद्यमानस्य वायोः भिन्नं प्रयोजनम् अन्तर्विद्यमानस्य वायोः भिन्नं प्रयोजनम् अतः अस्य किं तत्र किं वायुः एव वायुः इति सामान्यं वायुः इति भूतविशेषः तद् भूतविशेषः इत्येव यत्किञ्चित् वायुः यत् पञ्चभूतेषु वायुः अस्ति स एव परम् अत्र किञ्चित् विशिष्टं प्रयोजनमस्ति अस्य अतः अस्य नामान्तरं भवतु इदानीं तेषां प्रश्नानुगुणतया अन्यचालकत्वम् इति कदाचित् भ्रियते चेत् बहिः विद्यमानः वायुः अपि चालयति अन्तर्विद्यमानः चारुः किन्तु शरीरेन्द्रियधारकत्वं बहिर्विद्यमानवायोः नास्ति तदग्रे उच्यते शरीरेन्द्रियधारकत्वं यदस्ति तत् अध्यात्मं वायोः एव अस्ति अत एव तस्य अत एव तत् पृथक्तया तत्र व्यपदिश्यते प्राणः इति संज्ञया भवतु तद्भवतु भवति उभयत्र अस्ति किन्तु अत्र प्रयोजनं भिन्नं यथा इदानीम् इन्द्रियमस्ति तर्हि इन्द्रियं वस्तुगत्या भूतमेव खलु तर्हि इन्द्रियमिति पुनः किमर्थं तस्य विभागः इत्युक्तौ तस्य प्रयोजनं किञ्चिदस्ति तेन किञ्चित् कार्यविशेषः क्रियते इति कृत्वा यद्यपि तत् पार्थिवमेव घ्राणेन्द्रियं तथापि तत् घ्राणमिति किमर्थमुच्यते पृथिवी इत्येव वक्तुं शक्यते खलु इति चेत् घ्राणमिति संज्ञा किमर्थं दीयते इत्युक्तेत् गन्धसाक्षात्कारजनकत्वं गन्धग्राहकत्वम् इति तस्य वैशिष्ट्यम् अस्ति विशेषः कश्चन गुणः तदादृत्य तस्य घ्राणः इति संज्ञा यथा तद्वदेव रूपरहितस्पर्शवानेव अयं वायुर्भवतु तथापि शरीरेन्द्रियधारकत्वम् इति यदस्ति अयम् अत्र विशेषः गुणः अग्रे तदपि निरूप्यते एव अतः अस्य प्राणः इति संज्ञा इति अतः अयं न वायुः नापि तत्त्वान्तरम् इत्यतः न वायुक्रिये पृथगुपदेशात् इत्यनेन सिद्ध्यति इति तर्हि इदानीम् आशङ्का वायुमात्रं न वायुरेव इति न बहिर्विद्यमानः इति न परम् अध्यात्मं विद्यमानः प्राणः इति तस्य संज्ञा इत्येव वक्तव्यम् इति न तत्त्वान्तरं न तत्त्वान्तरमित्यनेन वायुवपेक्षया भिन्नं करणवृत्तिः यथा व्यवहारः न वायुमात्रं न तत्त्वान्तरं न वायुः इत्यपि वक्तुं न शक्यते वायुरेव इत्यपि वक्तुं न शक्यते इति अत्र विशेषः अत एव तत् तत्त्वं किम् इति चेत् प्राणाख्यम् इति कृत्वा तस्य पृथक् गणना तत्र कर्तव्या इति सिद्धम् इदानीम् आशङ्का तर्हि इदानीं शरीरस्य अन्तः विद्यमानः इति आगतं तर्हि शरीरस्य अन्तः कः विद्यते यः सर्वत्र विद्यते यः पदार्थः सर्वत्र जीवः शरीरस्य अन्तः एव जीवः भवति शरीरात् बहिस्तु जीवः इति संज्ञा नास्ति नाम किं प्रविशति इत्यादिकं सृष्टि नाम प्रक्रियासु तत्र श्रुतिषु किम् अनेन जीवेनात्मना अनुप्रविश्य नामरूपे व्याकरवाणी इत्यादिना शरीरस्य अन्तः एव जीवरूपेण नाम परब्रह्मणः प्रवेशः इत्युक्तं तथा किं जातं शरीरस्य अन्तः जीवः इति कश्चित् प्रसिद्धः स च स्वतन्त्रः
स्वातन्त्र्यम् इत्यनेन प्रकृते कर्तृत्वं भोक्तृत्वं च अभिप्रेतं स्वातन्त्र्यं। तर्हि इदानीं प्राणः अपि शरीरस्य अन्तः एव भवति, शरीरात् बहिस्तु नास्ति। यथा शरीरात् बहिः जीवः नास्ति तद्वत् शरीरात् बहिः प्राणः नास्ति। तर्हि एतत् साम्यात् तर्हि प्राणस्यापि स्वातन्त्र्यं स्यात्। स्वातन्त्र्यं नाम कर्तृत्वं भोक्तृत्वं वा स्यात्। तावता न श्रुतिष्वपि सुप्तेषु वागादिषु स एको जागर्ति, प्राण एकः एव जागर्ति, स एकः मृत्युना अनाप्तः। मृत्युना इत्यनेन सुषुप्त्यवस्थायामपि इन्द्रियाणि सर्वाण्यपि तत्र विलुप्तानि चेदपि अयम् एकस्तु जागर्ति, अतः अयं मृत्युना न आप्तः इति। एवं प्राण एव इतरान् प्राणान् रक्षति मातेव स्वपुत्रम् इति। अस्य स्थितौ एव अन्येषाम् इन्द्रियाणां स्थितिः न, अन्येषां तदेव इन्द्रियाणामपि प्राणः इत्येव संज्ञा बहुवचनप्रयोगे सति। तर्हि इतरान् प्राणान् नाम अमुख्यान् प्राणान् अयं मुख्यः प्राणः रक्षति मातेव स्वपुत्रान् इत्यादिकं तत्र श्रुतौ अपि तत्र स्तुतिः तत्र ज्ञायते। एतद्वशात् अस्य स्वातन्त्र्यं ज्ञायते। तर्हि जीववत् अन्यः अपि कश्चित् स्वतन्त्रः भवति इति अनेन भवति इति तत्तु नेष्यते। तर्हि कर्तृत्वं भोक्तृत्वं च जीवस्यैवेष्यते न तु प्राणस्य। तर्हि एतादृशी आपत्तिः इति आक्षेपे सति द्वितीयं सूत्रं भवति चक्षुरादिवत्तु तत्सहसिष्ट्यादिभ्यः इति। तु इत्यनेन चक्षुरादिवत् तु इति तु शब्देन तत्र तस्य स्वातन्त्र्यं तत्र निराक्रियते। चक्षुरादिवत् प्राणः अपि चक्षुरादिवत्। चक्षुरादिवत् इति साम्यं किम् इति चेत् यथा वा प्रकृतिस्थले प्रकृतिः इत्यनेन प्रकृते मन्त्री आदि सप्तप्रकृतिषु यत् उच्यते तत् स्वीकर्तुं शक्यते। तत्र यथा वा राजोपकारकत्वम् अन्येषां प्रकृतीनां मन्त्री पुरोहितादीनां प्रकृतीनां यथा वा राज उपकारकत्वं तद्वदेव अस्यापि प्राणस्य चक्षुरादीनां यथा वा जीवस्य सर्वार्थकारित्वे उपकरणत्वं नाम जीवस्य कर्तृत्वं भोक्तृत्वं प्रति च यथा वा चक्षुरादीनि इन्द्रियाणि सहकारीभूतानि भवन्ति तद्वत् प्राणोऽपि जीवस्य कर्तृत्वे भोक्तृत्वे च सहकारीभूतमेव भवति इत्यतः अस्य स्वातन्त्र्यं नास्ति, केवलं सहकारित्वमात्रम्। किमर्थं? न जीवः केन अन्तर्विद्यमानत्वात्, तत्र साम्यं किम् अन्तर्विद्यमानत्वात्, किन्तु प्राणस्य तत्र स्वातन्त्र्यम् इति नास्ति, किन्तु अयम् उपकरोति जीवस्य कर्तृत्वे भोक्तृत्वे च इत्यतः अस्य उपकारित्वमेव इति कृत्वा स्वातन्त्र्यं नास्ति। कथं तत् सह शिष्ट्यादिभ्यः, शिष्टिः नाम उपदेशः। तर्हि अमुख्यप्राणैः सह नाम चक्षुरादिभिः सह मुख्यस्य प्राणस्य उपदेशः नाम श्रूयते तत् सर्वत्र। यथा वा बृहद्रथन्तरशब्दः नाम बृहत् इति सामविशेषः, रथन्तरमिति सामविशेषः, अनयोः युगपत्प्रयोगः बहुधा दृश्यते। अतः समानप्रयोगवशात् सामत्वसाम्याद्वा यथा वा तेषां साम्यं तद्वदेव नाम तत्र सहप्रयोगः एव तत्र स्वीकृतः प्रयोजकत्वेन। तर्हि सहप्रयोगः सर्वत्र सहप्रयोगः साम्यम् उपदिशति नाम बोधयति द्योतयति। अतः अमुख्यप्राणैः सह प्राणसंवादेषु मुख्यस्य प्राणस्य उपदेशः सर्वत्र अस्ति इत्यनेन चक्षुरादिभिः सह अस्य साम्यं मुख्यस्य प्राणस्यापि साम्यं। कीदृशं साम्यं? कर्तृत्वभोक्तृत्वोपकारित्वरूपं साम्यम् अत्र ज्ञायते। अतः अस्य स्वातन्त्र्यम् इति आपत्तिर्नास्ति इति। तर्हि पूर्वोक्तरीत्या तर्हि भवतु। तर्हि इदानीं मुख्यस्य प्राणस्य स्वातन्त्र्यं नास्ति इति सिद्धं। तथापि इदानीं तर्हि अस्य कश्चित् विषयः कल्पनीयः। यतः चक्षुरादिसाम्यम् उक्तं, तर्हि अमुख्यप्राणसाम्यम् इत्यनेन अमुख्यानां प्राणानां यथा विषयः एकः विलक्षणः विशिष्टः अस्ति तद्वत् अत्रापि कल्पनीयं स्यात्। यतः तत्रापि यथा उक्तरीत्या रूपरसगन्धस्पर्शग्राहकत्वं वचनादानविहरण उत्सर्ग आनन्द किं प्रयोजकत्वं
एवं सर्वकालविषयकज्ञानजनकत्वम् इत्येवं रूपेण तत्र तत्र विशिष्य तत्र विशिष्टकार्याणि तत्र सन्ति। तर्हि प्रकृते कीदृशः विषयः अत्र कल्प्यते, विषयस्तु नास्ति इति कृत्वा मुख्यस्य प्राणस्य क्लेशः स्यात्। तर्हि विषयः कश्चित् कल्पनीयः वा इति चेत् उच्यते अकरणत्वाच्च न दोषस्तथा हि दर्शयति इति। नाम चक्षुरादीनां करणानां विषयसापेक्षता अस्ति। विषयम् आश्रित्यैव तस्य सत्ता। यदि तत्र दर्शनरूप कार्यं न स्यात् तर्हि तत् करणस्य अपेक्षा न स्यात् इत्येवं रूपेणैव पूर्वं सप्तगत्यधिकरणे निर्णीतम्। इत्यतः तस्य विषयसापेक्षत्वम् अस्ति। किमर्थम् इति चेत् करणत्वात् तेषाम् इति। प्रकृते तु प्राणः न करणम्, अकरणत्वात् प्राणस्य अकरणत्वात् तथा विशेषापेक्षा नास्ति। तर्हि विशेषापेक्षा नास्ति चेत् अपेक्षा नास्ति चेत् तर्हि कथम् अस्य किं प्रयोजनमस्य स्यात्? किमर्थं तर्हि प्राणः अङ्गीकार्यः इति चेत् तत्र किञ्चित् विलक्षणं यत् कार्यं यत् एकादशैरपि अमुख्यप्राणैः न निर्वोढुं शक्यते तादृशं कार्यं किञ्चित् अत्र विद्यते। तथा हि दर्शयति। किं तत् इति चेत् प्राणसंवादेषु अतः प्राणाः अहं श्रेयसि व्यूदिरे इत्यारभ्य तत्र प्राणेषु तत्र परस्परं विवादः। अहं किम् उत्कृष्टः, अहं श्रेष्ठः इति तत्र विवादः आरब्धः। तदा आसीत् यस्मिन् उत्क्रान्ते शरीरं पापिष्ठतरमिव दृश्यते सवश्रेष्ठः इत्यनेन यस्य उत्क्रमणे सति यस्य अभावे सति शरीरात् बहिर्गमने सति सर्वमपि शरीरं नष्टमिव भवति तत् तेषु श्रेष्ठः इति। तर्हि तदारभ्य वागादीनि इन्द्रियाणि एकैकं तत्र उत्क्रामन्ते। वागीन्द्रियम् आदौ बहिर्गच्छति। तर्हि किं जायते इत्युक्तौ वाग्व्यापारमात्रं न भवति, तदतिरिक्तं सर्वमपि पूर्ववदेव तत्र व्यवहरति इति कृत्वा इति भवति। किन्तु यदा प्राणस्य उच्चक्रमिषा भवति तदा तु सर्वमपि शरीरम् इन्द्रियसहितं शरीरं शिथिलं भवति। तर्हि तदा निश्चितं भवति यत् प्राणः यः भवति सः श्रेष्ठः इति। तदानीं तान् वरिष्ठः प्राण उवाच मा मोहमापद्यथ अथैतत् पञ्चधा आत्मानं प्रविभज्य एतद् बाणमवष्टभ्य विधारयामि इति प्राणः उपदिशति। अतः मा मोहमापत्स्यथ भवत्सु पुनः अयं विवादः मा भूत् अहमेव श्रेष्ठः अहमेव एतस्मिन् शरीरे पञ्चधा विभक्तः सन् इदं शरीरं विधारयामि। तर्हि अस्य शरीरस्य स्थितौ भवतां व्यापारेषु च अहमेव धारकः मद्विना शरीरम् इन्द्रियञ्च कार्यकारी न भवति इति कृत्वा तत्र उपदिष्टं भवति। तर्हि अनेन ज्ञायते यत् किं विशिष्टं कार्यं प्राणस्य इत्युक्तौ शरीरेन्द्रियधारकत्वम् इति। एवमेव यस्मिन् उत्क्रान्ते उत्क्रान्तो भविष्यामि यस्मिन् स्थिते यस्मिन् उत्क्रान्ते उत्क्रान्तो भविष्यामि स प्राणमसृजत इति तत्र प्राणस्य इदं नाम यस्मिन् उत्क्रान्ते सति उत्क्रान्तः भविष्यामि यस्मिन् वा प्रतिष्ठिते प्रतिष्ठास्यामि इति सृष्ट्यवस्थायामपि यत् सत्त्वे शरीरे अहं भवामि यस्य उत्क्रान्तौ सत्यां शरीराद् उत्क्रान्तो भवामि कीदृशः सः इति तं तत्त्वं मनसि निधार्य स प्राणमसृजत इति प्राणस्य सृष्टौ तस्य प्रयोजनमपि अनेन निश्चितं भवति इत्यनेन इत्यतः तस्य विषयः कश्चित् करणान् अन्येषाम् अमुख्यानां यथा वा तत्र अपेक्षते तद्वत् प्रकृते नास्ति इति कृत्वा न कश्चित् दोषः इति। तर्हि तृतीयं सूत्रं सम्पन्नं। किन्तु इदानीं प्रश्नः भवति भवतु यः मुख्यं वाक्यमत्र आसीत् यः प्राणः स वायुः स एष वायुः पञ्चविधः प्राणापानो व्यान उदानः समानः इति अस्ति। तर्हि एतावता
यः प्राणः स वायुः इति पर्यन्तं निर्णीतं, किन्तु अस्य पञ्चवृत्तिः इति कथं सम्भवति? प्राणापानो व्यानरूपेण एकः एव प्राणः इति उच्यते मुख्यः, पुनस्तस्य पञ्चधा तत्र विभागः कथम् इति आशङ्कायाम् अत्र अन्तिमं सूत्रं भवति पञ्चवृत्तिर्मनोवद् व्यपदिश्यते इति। अयं प्राणः पञ्चवृत्तिः नाम तत्र पञ्चवृत्तिविशिष्टः मनोवत् इति। मनसः यथा वा तत्र व्याख्यात्रयं नाम त्रिविधं तत्र सम्भवति। यत् एकं तु भवति रूपरसगन्धस्पर्शरूप पञ्च विषयकज्ञानजनकत्वात् मनः यथा वा पञ्चधा इति वक्तुं शक्यते। मनसः यथा वा पञ्चवृत्तयः भवन्ति, न तु तत्र कामसङ्कल्पो विचिकित्सा इत्यादिकं स्वीकर्तव्यं, परम् एताः पञ्चवृत्तयः रूपरसगन्धस्पर्शशब्दविषयकः विषयिण्याः वृत्तयः पञ्च यथा वा तद्वद् मनः इति एकः। यदि तथा नास्ति, मनसः अनेकाः वृत्तयः श्रूयन्ते इति कृत्वा न सम्भवति इति यदुच्यते, तर्हि परमतम् अप्रतिषिद्धम् अनुमतं भवति इति न्यायेन योगसूत्रेषु मनसः याः पञ्चवृत्तयः उच्यन्ते किं प्रमाणविपर्ययविकल्पनिद्रास्मृतयः इति पञ्चवृत्तयः, ताः तत्स्वीकृत्य मनसः यथा वा पञ्चवृत्तयः भवन्ति तद्वत् प्राणस्य इति। अथवा अनेकवृत्तित्वमेव मनसः पञ्चवृत्तित्वम् इत्यनेन अभिप्रेतं, मनोवत् इत्यनेन अभिप्रेतं, तद्वा स्वीकृत्य तत्साम्यं प्रकृते किं प्राणस्यापि। तर्हि प्राणस्य पञ्चवृत्तयः किमर्थं कल्पनीयाः इति चेत् एकैकस्यापि अवान्तरभेदस्य किं स्वभावभेदात् नाम तस्य कार्यभेदात्। यथा वा प्राणः नाम प्राग्वृत्तिः उच्छ्वासकर्मा, उच्छ्वासः नाम बहिर्गमनम्। इदं किञ्चित् अत्र योगशास्त्रेण सह विरोधः, नाम हठयोग प्रदीपिकादिषु प्राणः नाम यः वायुः अन्तर्गच्छति सः प्राणः इति उच्यते, किन्तु अत्र प्राग्वृत्तिः इत्यनेन प्राग्वृत्तिः उच्छ्वासः नाम बहिर्गमनं यदस्ति वायोः सः प्राणः इति। एवमेव अपानः नाम अर्वाग्वृत्तिः निश्वासकर्मा, नाम यः वायुः अन्तः स्वीक्रियते सः अपानः। अत एव अपानस्य श्रेष्ठत्वम् उच्यते। अपानेनैव इदं सर्वं किं न शरीरं स्थितं भवति इत्यादिकम् उच्यते। इदानीं अहं न स्मरामि श्रुतिवाक्यानि, न तथा नास्ति, तदेव उच्यते। अत्र कश्चन भेदः अस्ति। अपानः इत्यनेन यः प्राणः अन्तः स्वीक्रियते, वायुः अन्तः स्वीक्रियते, सः अपानः अर्वाग्वृत्तिः इति। उदानः न प्राणपान व्यानः नाम प्राण अपानयोः मध्ये विद्यमानः वीर्यवत्कर्म हेतुः, सः व्यानः इति। उदानः इति उत्क्रमणहेतुः ऊर्ध्वगमन शीलः उत्क्रमणहेतुः, नाम यदा शरीरात् जीवः बहिर्गच्छति तदा उदानः कारणं भवति, उत्क्रमणहेतुः। देशः अत्र विशिष्य नोक्तम्, अत्र देशः इति विशिष्य नोक्तम्, एवं कोशे उच्यते एवम्। अतः एव क्वचित् किञ्चिदिव वैलक्षण्यम् अत्र भाष्ये दृश्यते। अतः अनन्तरं समानः नाम यः समं सर्वेष्वङ्गेषु अशित अन्नरसान् नयति इति समानः। नाभिवर्ति इति साधारणतया उच्यते, अत्र किन्तु प्रदेशविशेषः न उच्यते, कर्मभेदः एव तत्र उच्यते। इत्येवं रूपेण तत्तत् कर्मभेदवशात् अत्र एकः अपि वायुः पञ्चधा तत्र विज्ञायते इत्यनेन यः प्राणः स वायुः स एष वायुः प्राणापानो व्यान उदानः समानः इत्यनेन प्राणः इति वायुवपेक्षया अतिरिक्तः अध्यात्मं विद्यमानः पञ्चव्यूहः, आपन्नपञ्चव्यूहः इत्यनेन पञ्चवृत्तिविशिष्टः भवति अयं प्राणः, अयमेव मुख्यप्राणः इति कथ्यते इति अत्र अस्मिन् अधिकरणे निश्चीयते इति विरमामि। तत्र तु प्रायः सर्वासां देवतानां ब्रह्मपरत्वात् शब्दवाच्यत्वम् उपपादयितुं शक्यते।
हा अत्रापि तदेव अध्यात्ममेव विद्यमानः वायुः धनञ्जयः इति सर्वव्यापी नास्ति न जहाति मृतं वापि सर्वव्यापी मरणोत्तरं यद्वशात् मरणानन्तरं यः सर्वव्यापी सर्वव्यापी वायुः धनञ्जयः सः उपप्राणः खलु उपप्राणः मुख्यप्राणः नास्ति प्राणापानव्यानदान समानः इत्येव पञ्चवायवः यदुच्यते नागश्च कूर्मः कृकरो देवदत्तो धनञ्जयः इति तत् उपप्राणाः इति उच्यन्ते प्रायशः अत्र उपनिषत्सु प्राणाः इति यदा बहुवचनम् उच्यते इन्द्रियाणि। तदा इन्द्रियाणि प्राणः इति एकवचनेन यदा प्रयोगः तदा मुख्यप्राणः कदाचित् कदाचित् हिरण्यगर्भः कदाचित् परब्रह्म इति त्रेधा अपि तत्र दृश्यते अतः तत्र प्रकरणविशेषेणैव तद् ज्ञातव्यं भवति सत्यम् एवं प्रथमं पुनः प्राणः इति अस्ति तयोः भेदः कः इति इदमेव खलु नाम सर्वत्र यथा वा किं अनुगतः धर्मः प्राणत्वम् इति यथा वा उच्यते खलु किं सः प्राणः कुत्र भवति इति वा स्थानं किमपि स्थानविशेषस्तु भाष्ये न उक्तः अस्माभिः अन्यस्मादेव ज्ञातव्यं किम् अन्यशास्त्रेभ्यः एव ज्ञातव्यं कोशे तु हृदि प्राणोगुदे हृदि प्राणोगुदेपानः समानो नाभिसंस्थितः तद्वदेव स्वीकर्तव्यं किन्तु अत्र स्थानविशेषे तत्र प्रायः किम् उद्देश्यं नास्ति यतः हठयोगादिग्रन्थेषु चेत् तदपेक्षते यतः तदादृत्यैव तेषाम् अन्याः प्रक्रियाः भवन्ति इति कृत्वा किन्तु अत्र तु केवलं तेषां कर्म किं तस्य प्रयोजनं किम् इति आश्रित्यैव अत्र उच्यते इत्यतः स्थानभेदः नोक्तः तावता अनुक्तत्वात् न भवति इति तु नाभिप्रेतः इति मम भाति एवम् अनुक्तम् अन्यस्मात् अत एव अत्र उच्यते इदं परमतम् अप्रतिषिद्धम् अनुमतं भवति इत्यनेन यः विषयः योगशास्त्रेण सह नाम अप्रतिषिद्धः तदत्र स्वीक्रियते अतः क्लेशः नास्ति केवलं मम तु कुत्र वैमत्यं दृष्टमित्युक्तौ प्राण अपानयोः लक्षणं यदत्र उक्तं तत् हठयोगादिग्रन्थेषु यल्लक्षणमुक्तं तस्मात् विपरीतमत्र अस्ति इति अयं भेदः निश्वासः बहिः अत्र विपरीतमेव उक्तं विपरीततयापि वर्तते अतः रत्नप्रभायाम् इदं विशिष्य उच्छ्वासनिश्वासशब्दयोः विशिष्य तत्र व्याख्यानं कृतम् ऊर्ध्व किम् अन्तर्नयनं बहिर्नयनम् एवं विभिन्नतया एव तत्र आप्ते डिक्षनरी मध्येपि प्राणापानशब्दोः विवरणकाले एवमेव अदे उच्छ्वासनिश्वासविवरणकाले एव एवं विपरीतार्थोऽपि तैः रिकार्ड् कृतः अर्थः धन्यवादः भोः